ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र चुरादिप्रकरणं पठन्तः स्मः। तिङन्तभागे चुरादिप्रकरणस्यास्य अस्माकं क्रमे पञ्चविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चविंशे पाठे तत्र आदौ तावत् वयं धातुं पठितवन्तः। आङ् क्रन्दसातत्ये नाम अस्य अवशिष्टानि यानि रूपाणि आसन् तानि सर्वाणि अपि वयं पठितवन्तः। तदनन्तरं प्रकृते केचन व्याख्याभेदं कुर्वन्ति। आङ् उपसर्गपूर्वकः घुषिः यः वर्तते सः सातत्यार्थके णिचन् लभते इति अपि केचन कथयन्ति। तन्मते अपि अस्माभिः रूपाणि उक्तानि। ततः लसशिल्पयोगे तसि भूष अलङ्करणे अर्हपूजायां ज्ञानियोगे भजविश्राणने एते धातवः पठिताः। तदनन्तरं शुधु प्रसहने प्रसहनार्थे शुधु इति धातुः अस्माभिः पठ्यमानः अस्ति। गतपाठस्य अन्ते व्याख्यायाः अथवा गतपाठे व्याख्यापङ्क्तयः इत्थमासन्। यद्वा आङ् इत्यनन्तरं घुषिरित्यनुवर्तते क्रन्दसातत्ये इत्यर्थनिर्देशः तदाह अन्येत्विति लसशिल्पयोगे इति कौशले इत्यर्थः तसि भूषेति अत्र तसिः प्रायेण अवपूर्वः तदाह अवतंसयतीति ज्ञानियोग इति आङ् पूर्वः तदाह आज्ञापयतीति आदन्तत्वात् पुक् अजिज्ञपत् इति तत्र एतावान् भागः व्याख्यायाः च अस्माभिः पठितः। अयम् अस्मत्क्रमे पञ्चविंशः पाठः अभूत् सम्पन्नः। अधुना तावत् चुरादिप्रकरणस्यास्य षड्विंशः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र शुधुप्रसहने इति धातोः रूपाणि अस्माभिः पठ्यमानानि सन्ति। तत्र लट आरभ्य लृटं यावत् रूपाणि उक्तानि। अधुना तावत् लुटः रूपाणि अस्माभिः अग्रे वक्तव्यानि सन्ति। लुटि परस्मैपदपक्षे शर्धयतु शर्धयतात् शर्धयतां शर्धयन्तु शर्धय शर्धयतात् शर्धयतं शर्धयत शर्धयानि शर्धयाव शर्धयाम इति इमानि रूपाणि भवन्ति। आत्मनेपदपक्षे शर्धयतां शर्धयेतां शर्धयन्तां शर्धयस्व शर्धयेथां शर्धयध्वं शर्धयै शर्धयावहै शर्धयामहै। ततः लङि आत्मनेपदपक्षे परस्मैपदपक्षे अशर्धयत् अशर्धयताम् अशर्धयन् अशर्धयः अशर्धयतम् अशर्धयत अशर्धयम् अशर्धयाव अशर्धयाम। आत्मनेपदपक्षे अशर्धयता अशर्धयेताम् अशर्धयन्त अशर्धयथाः अशर्धयेथाम् अशर्धयध्वम् अशर्धये अशर्धयावहि अशर्धयामहि। ततः विधिलिङि परस्मैपदपक्षे शर्धयेत् शर्धयेतां शर्धयेयुः शर्धयेः शर्धयेतं शर्धयेत शर्धयेयं शर्धयेव शर्धयेम। आत्मनेपदपक्षे शर्धयेत शर्धयेयातां शर्धयेरन् शर्धयेथाः शर्धयेयाथां शर्धयेध्वं शर्धयेय शर्धयेवहि शर्धयेमहि। आशीर्लिङि परस्मैपदपक्षे शर्ध्यात् शर्ध्यास्तां शर्ध्यासुः शर्ध्याः शर्ध्यास्तं शर्ध्यास्त शर्ध्यासं शर्ध्यास्व शर्ध्यास्म। आत्मनेपदपक्षे शर्धयिशीष्ट शर्धयिषीयास्तां शर्धयिषीरन् शर्धयिशीष्ठाः शर्धयिषीयास्थां शर्धयिषीढ्वं
शर्धयिषीय शर्धयिषीवहि शर्धयिषीमहि। ततः लुङि परस्मैपदपक्षे अशीश्रुधत् अशीश्रुधताम् अशीश्रुधन् अशीश्रुधथाः अशीश्रुध नैव तत्र उदित्वाद् इड्विकल्पः भवति खलु, अतः इडपक्षे इडभावपक्षे च रूपभेदः भवति। अतः परस्मैपदपक्षे अशीश्रुधत् अशीश्रुधताम् अशीश्रुधन् अशीश्रुधः अशीश्रुधतम् अशीश्रुधता अशीश्रुधम् अशीश्रुधाव अशीश्रुधाम इति एकविधानि रूपाणि भवन्ति। अपराणि च अशशर्धत् अशशर्धताम् अशशर्धन् अशशर्धः अशशर्धतम् अशशर्धता अशशर्धम् अशशर्धाव अशशर्धाम इति इमानि च रूपाणि भवन्ति। आत्मनेपदपक्षे अशीश्रुधता अशीश्रुधते अशीश्रुधेताम् अशीश्रुधन्त अशीश्रुधथाः अशीश्रुधेथाम् अशीश्रुधध्वम् अशीश्रुधे अशीश्रुधावहि अशीश्रुधामहि। आत्मनेपदपक्षे अशशर्धता अशशर्धेताम् अशशर्धन्त अशशर्धथाः अशशर्धेथाम् अशशर्धध्वम् अशशर्धे अशशर्धावहि अशशर्धामहि। ततः लृङि परस्मैपदपक्षे अशर्धयिष्यत् अशर्धयिष्यताम् अशर्धयिष्यन् अशर्धयिष्यः अशर्धयिष्यतम् अशर्धयिष्यता अशर्धयिष्यम् अशर्धयिष्याव अशर्धयिष्याम। आत्मनेपदपक्षे अशर्धयिष्यता अशर्धयिष्येताम् अशर्धयिष्यन्त अशर्धयिष्यथाः अशर्धयिष्येथाम् अशर्धयिष्यध्वम् अशर्धयिष्ये अशर्धयिष्यावहि अशर्धयिष्यामहि। उदितकरणसामर्थ्यात् प्रकृते णिजभावपक्षोऽपि भवति इति पूर्वम् अस्माभिः द्युधातुपठनसन्दर्भे अपि विस्तरेण पठितं। लुङः मूले द्विविधं रूपं यद् उक्तमस्ति तद्विषये अपि अस्माभिः उक्तमेव। अधुना तावत् णिजभावपक्षे रूपाणि कथयामः। लटि शर्धति शर्धतः शर्धन्ति शर्धसि शर्धथः शर्धथ शर्धामि शर्धावः शर्धामः। लिटि शशर्ध शश्रुधतुः शश्रुधुः शशर्धिथ शश्रुधथुः शशर्ध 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 शशर्धिव शशर्धिम एवं खलु। शशर्ध शश्रुधिव शश्रुधिम इति एवं स्यात्। लुटि शर्धिता शर्धितारौ शर्धितारः शर्धितासि शर्धितास्थः शर्धितास्था शर्धितास्मि शर्धितास्वः शर्धितास्मः। लृटि शर्धिष्यति शर्धिष्यतः शर्धिष्यन्ति शर्धिष्यसि शर्धिष्यथः शर्धिष्यथा शर्धिष्यामि शर्धिष्यावः शर्धिष्यामः। लोटि शर्धतु शर्धतां शर्धतु शर्धतात् शर्धतां शर्धन्तु शर्धशर्धतात् शर्धतं शर्धत शर्धानि शर्धाव शर्धाम। लङि अशर्धत् अशर्धताम् अशर्धन् अशर्धः अशर्धतम् अशर्धता अशर्धम् अशर्धाव अशर्धाम। विधिलिङि शर्धेत् शर्धेतां शर्धेयुः शर्धेः शर्धेतं शर्धेत शर्धेयं शर्धेव शर्धेम। आशीर्लिङि शुद्ध्यात् शुद्ध्यास्तां शुद्ध्यासुः शुद्ध्याः शुद्ध्यास्तं शुद्ध्यास्त शुद्ध्यासं शुद्ध्यास्व शुद्ध्यास्म। लुङि अशर्धीत् अशर्धिष्टाम् अशर्धिषुः अशर्धीः अशर्धिष्टम् अशर्धिष्ट अशर्धिषम् अशर्धिष्व अशर्धिष्म। आत्मनेपदपक्षे अशर्धिष्यत् अशर्धिष्यताम् अशर्धिष्यन् अशर्धिष्यः अशर्धिष्यतम् अशर्धिष्यता अशर्धिष्यम् अशर्धिष्याव अशर्धिष्याम। ततः अग्रे धातुः भवति यता इति। कस्मिन् अर्थे भवति पश्यामः। यत निकारोपस्कारयोः इति। यत इति तत्र व्याख्याता कथयति तालव्यान्तस्थादिः तालव्यान्तस्थादिः नाम तालव्यान्तः अन्तस्थादिः च वर्तते नाम तकारान्तः यकारादिश्च इति भावः। यत्नो वा प्रैषो वा निकारः सम्यक् निकारः निकारशब्दस्य एवम् अर्थद्वयं भवति। उपस्कारः नाम कस्मिंश्चित् कर्मणि प्रवर्तनम् उपस्कारः इत्युच्यते।
व्याख्यात्रा रूपद्वयं दत्तं। लटः एकं रूपं यातयति, लुङः च अपरं रूपम् अयीयतत् इति। अस्तु, वयं क्रमशः सर्वाणि रूपाणि अत्र कथयामः। तत्र लटि परस्मैपदपक्षे यातयति, यातयतः, यातयन्ति, यातयसि, यातयथः, यातयथ, यातयामि, यातयावः, यातयामः। आत्मनेपदपक्षे यातयते, यातयेते, यातयन्ते, यातयसे, यातयेथे, यातयध्वे, यातये, यातयावहे, यातयामहे। लिटि परस्मैपदपक्षे यातयाञ्चकार, यातयाञ्चक्रतुः, यातयाञ्चक्रुः, यातयाञ्चकर्थ, यातयाञ्चक्रतुः, यातयाञ्चक्र, यातयाञ्चकार, यातयाञ्चकर, यातयाञ्चकृव, यातयाञ्चकृम। भुवि लिटि यातयां बभूव, यातयां बभूवतुः, यातयां बभूवुः, यातयां बभूविथ, यातयां बभूवथुः, यातयां बभूव, यातयां बभूव, यातयां बभूविव, यातयां बभूविम। असि लिटि यातयामास, यातयामासतुः, यातयामासुः, यातयामासिथ, यातयामासथुः, यातयामास, यातयामास, यातयामासिव, यातयामासिम। आत्मनेपदपक्षे यातयाञ्चक्रे, यातयाञ्चक्राते, यातयाञ्चक्रिरे, यातयाञ्चकृषे, यातयाञ्चक्राथे, यातयाञ्चकृड्भे, यातयाञ्चक्रे, यातयाञ्चकृपहे, यातयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे यातयिता, यातयितारौ, यातयितारः, यातयितासि, यातयितास्थः, यातयितास्थ, यातयितास्मि, यातयितास्वः, यातयितास्मः। आत्मनेपदपक्षे यातयिता, यातयितारौ, यातयितारः, यातयितासे, यातयितासाथे, यातयिताद्भे, यातयिताहे, यातयितास्वहे, यातयितास्महे। लृटि परस्मैपदपक्षे यातयिष्यति, यातयिष्यतः, यातयिष्यन्ति, यातयिष्यसि, यातयिष्यथः, यातयिष्यथ, यातयिष्यामि, यातयिष्यावः, यातयिष्यामः। आत्मनेपदपक्षे यातयिष्यते, यातयिष्येते, यातयिष्यन्ते, यातयिष्यसे, यातयिष्येथे, यातयिष्यध्वे, यातयिष्ये, यातयिष्यावहे, यातयिष्यामहे। लोटि परस्मैपदपक्षे यातयतु, यातयतां, यातयतु, यातयतात्, यातयतां, यातयन्तु, यातय, यातयतात्, यातयतं, यातयत, यातयानि, यातयाव, यातयाम। आत्मनेपदपक्षे यातयतां, यातयेतां, यातयन्तां, यातयस्व, यातयेथां, यातयध्वं, यातयै, यातयावहै, यातयामहै। लङि परस्मैपदपक्षे अयातयत्, अयातयताम्, अयातयन्, अयातयः, अयातयतम्, अयातयत, अयातयम्, अयातयाव, अयातयाम। आत्मनेपदपक्षे अयातयत, अयातयेताम्, अयातयन्त, अयातयथाः, अयातयेथाम्, अयातयध्वम्, अयातये, अयातयावहि, अयातयामहि। विधिलिङि परस्मैपदपक्षे यातयेत्, यातयेतां, यातयेयुः, यातयेः, यातयेतं, यातयेत, यातयेयं, यातयेव, यातयेम। आत्मनेपदपक्षे यातयेत, यातयेयातां, यातयेरन्, यातयेथाः, यातयेयाथां, यातयेध्वं, यातयेय, यातयेवहि, यातयेमहि। ततः आशीर्लिङि परस्मैपदपक्षे यात्यात्, यात्यास्तां, यात्यासुः, यात्याः, यात्यास्तं, यात्यास्त, यात्यासं, यात्यास्व, यात्यास्म। आत्मनेपदपक्षे यातयीषीष्ट, यातयीषीयास्तां, यातयीषीरन्, यातयीषीष्ठाः, यातयीषीयास्थां, यातयीषीढ्वं, यातयीषीय, यातयीषीवहि, यातयीषीमहि। ततः लुङि परस्मैपदपक्षे अयीयतत् इति मूले अपि व्याख्यात्ररूपं दत्तमस्ति। अयीयतत्, अयीयतताम्, अयीयतन्, अयीयतः, अयीयततम्, अयीयतत, अयीयतम्, अयीयताव, अयीयताम। सम्यक्। आत्मनेपदपक्षे अयीयतत, अयीयतेताम्, अयीयतन्त, अयीयतथाः, अयीयतेथाम्, अयीयतध्वम्, अयीयते, अयीयतावहि, अयीयतामहि। लृङि परस्मैपदपक्षे अयातयिष्यत्, अयातयिष्यताम्, अयातयिष्यन्, अयातयिष्यः, अयातयिष्यतम्, अयातयिष्यत, अयातयिष्यम्, अयातयिष्याव, अयातयिष्याम। आत्मनेपदपक्षे
अयातयिष्यत अयातयिष्येताम् अयातयिष्यन्त अयातयिष्यथाः अयातयिष्येथाम् अयातयिष्यध्वम् अयातयिष्ये अयातयिष्यावहि अयातयिष्यामहि इति अस्य धातोः रूपाणि भवन्ति। अग्रे रक लग आस्वादने आस्वादनार्थकं धातुद्वयम् इदं भवति। अत्र रक इत्येतस्य रूपाणि आदौ कथयामः। धातुद्वयमपि सकर्मकं भवति। तत्र णिचि उपधः वृद्धौ राकि इति धातुः सिद्धः भवति। लग इत्यस्य च लागी इति सिद्धः भवति। राकि इत्येतस्य रूपाणि आदौ वदामः। राकयति राकयतः राकयन्ति राकयसि राकयथः राकयथ राकयामि राकयावः राकयामः। आत्मनेपदपक्षे राकयते राकयेते राकयन्ते राकयसे राकयेथे राकयध्वे राकये राकयावहे राकयामहे। लिटिपरस्मैपदपक्षे राकयाञ्चकार राकयाञ्चक्रतुः राकयाञ्चक्रुः राकयाञ्चकर्थ राकयाञ्चक्रतुः राकयाञ्चक्र राकयाञ्चकार राकयाञ्चकर राकयाञ्चकृव राकयाञ्चकृम। भुवि लिटि राकयां बभूव राकयां बभूवतुः राकयां बभूवुः राकयां बभूविथ राकयां बभूवथुः राकयां बभूव राकयां बभूव राकयां बभूविव राकयां बभूविम। असि लिटि राकयामास राकयामासतुः राकयामासुः राकयामासिथ राकयामासथुः राकयामास राकयामास राकयामासिव राकयामासिम। ततः आत्मनेपदपक्षे राकयाञ्चक्रे राकयाञ्चक्राते राकयाञ्चक्रिरे राकयाञ्चकृषे राकयाञ्चक्राथे राकयाञ्चकृढ्वे राकयाञ्चक्रे राकयाञ्चकृवहे राकयाञ्चकृमहे। लुटिपरस्मैपदपक्षे राकयिता राकयितारौ राकयितारः राकयितासि राकयितास्थः राकयितास्था राकयितास्मि राकयितास्वः राकयितास्मः। आत्मनेपदपक्षे राकयिता राकयितारौ राकयितारः राकयितासे राकयितासाथे राकयिताध्वे राकयिताहे राकयितास्वहे राकयितास्महे। लृटिपरस्मैपदपक्षे राकयिष्यति राकयिष्यतः राकयिष्यन्ति राकयिष्यसि राकयिष्यथः राकयिष्यथ राकयिष्यामि राकयिष्यावः राकयिष्यामः। आत्मनेपदपक्षे राकयिष्यते राकयिष्येते राकयिष्यन्ते राकयिष्यसे राकयिष्येथे राकयिष्यध्वे राकयिष्ये राकयिष्यावहे राकयिष्यामहे। लोटिपरस्मैपदपक्षे राकयतु राकयतां राकयतु राकयतात् राकयतां राकयन्तु राकय राकयतां राकय राकयतात् राकयतं राकयत राकयाणि राकयाव राकयाम। नैव राकयानि णत्वं न भवेत् खलु। आत्मनेपदपक्षे राकयतां राकयेतां राकयन्तां राकयस्व राकयेथां राकयध्वं राकयै राकयावहै राकयामहै। लङिपरस्मैपदपक्षे अराकयत् अराकयताम् अराकयन् अराकयः अराकयतम् अराकयत अराकयम् अराकयाव अराकयाम। आत्मनेपदपक्षे अराकयत अराकयेताम् अराकयन्त अराकयथाः अराकयेथाम् अराकयध्वम् अराकये अराकयावहि अराकयामहि। विधिलिङ्गपरस्मैपदपक्षे राकयेत् राकयेतां राकयेयुः राकयेः राकयेतं राकयेत राकयेयं राकयेव राकयेम। आत्मनेपदपक्षे राकयेत राकयेयातां राकयेरन् राकयेथाः राकयेयाथां राकयेध्वं राकयेय राकयेवहि राकयेमहि। आशीलिङ्गपरस्मैपदपक्षे राक्यात् राक्यास्तां राक्यासुः राक्याः राक्यास्तं राक्यास्ता राक्यासं राक्यास्व राक्यास्म। आत्मनेपदपक्षे राकयिषीष्ट राकयिषीयास्तां राकयिषीरन् राकयिषीष्ठाः राकयिषीयास्थां राकयिषीढ्वं राकयिषीय राकयिषीवहि राकयिषीमहि। लुङिपरस्मैपदपक्षे अरीरकत् अरीरकताम् अरीरकन् अरीरकः अरीरकतम् अरीरकत अरीरकम् अरीरकाव अरीरकाम। आत्मनेपदपक्षे अरीरकता अरीरकेताम् अरीरकन्त
अरीरकथाः अरीरकेथाम् अरीरकध्वम् अरीरके अरीरकावहि अरीरकामहि। लृङि परस्मैपदपक्षे अराकयिष्यत् अराकयिष्यताम् अराकयिष्यन् अराकयिष्यः अराकयिष्यतम् अराकयिष्यत अराकयिष्यम् अराकयिष्याव अराकयिष्याम। आत्मनेपदपक्षे अराकयिष्यत अराकयिष्येताम् अराकयिष्यन्त अराकयिष्यथाः अराकयिष्येथाम् अराकयिष्यध्वम् अराकयिष्ये अराकयिष्यावहि अराकयिष्यामहि। ततः लागी इत्येतस्य नाम लग अस्ति खलु अग्रे धातुः तस्य लटि परस्मैपदपक्षे लागयति लागयतः लागयन्ति लागयसि लागयत्थः लागयथः लागयामि लागयावः लागयामः। आत्मनेपदपक्षे लागयते लागयेते लागयन्ते लागयसे लागयेथे लागयध्वे लागये लागयावहे लागयामहे। लिटि परस्मैपदपक्षे लागयाञ्चकार लागयाञ्चक्रतुः लागयाञ्चक्रुः लागयाञ्चकर्थ लागयाञ्चक्रतुः लागयाञ्चक्र लागयाञ्चकार लागयाञ्चकर लागयाञ्चकृव लागयाञ्चकृम। लिटि भुवि भुवि लिटि लागयां बभूव लागयां बभूवतुः लागयां बभूवुः लागयां बभूविथ लागयां बभूवतुः लागयां बभूव लागयां बभूव लागयां बभूविव लागयां बभूविम। असिलटि असिलिटि लागयामास लागयामासतुः लागयामासुः लागयामासिथ लागयामासथुः लागयामास लागयामास लागयामासिव लागयामासिम। लुटि परस्मैपदपक्षे लागयिता लागयितारौ लागयितारः लागयितासि लागयितास्थः लागयितास्थ लागयितास्मि लागयितास्वः लागयितास्मः। आत्मनेपदपक्षे लागयिता लागयितारौ लागयितारः लागयितासे लागयितासाथे लागयिताध्वे लागयिताहे लागयितास्वहे लागयितास्महे। लृटि परस्मैपदपक्षे लागयिष्यति लागयिष्यतः लागयिष्यन्ति लागयिष्यसि लागयिष्यथः लागयिष्यथ लागयिष्यामि लागयिष्यावः लागयिष्यामः। आत्मनेपदपक्षे लागयिष्यते लागयिष्येते लागयिष्यन्ते लागयिष्यसे लागयिष्येथे लागयिष्यध्वे लागयिष्ये लागयिष्यावहे लागयिष्यामहे। लोटि परस्मैपदपक्षे लागयतु लागयतात् लागयतां लागयन्तु लागय लागयतात् लागयतं लागयत लागयानि लागयाव लागयाम। आत्मनेपदपक्षे लागयतां लागयेतां लागयन्तां लागयस्व लागयेथां लागयध्वं लागयै लागयावहै लागयामहै। ततः लङि परस्मैपदपक्षे अलागयत् अलागयताम् अलागयन् अलागयः अलागयतम् अलागयत अलागयम् अलागयाव अलागयाम। आत्मनेपदपक्षे अलागयत अलागयेताम् अलागयन्त अलागयथाः अलागयेथाम् अलागयध्वम् अलागये अलागयावहि अलागयामहि। विधिलिङि परस्मैपदपक्षे लागयेत लागयेतां लागयेयुः लागयेः लागयेतं लागयेत लागयेयं लागयेव लागयेम। आत्मनेपदपक्षे लागयेत लागयेयातां लागयेरन् लागयेथाः लागयेयाथां लागयेध्वं लागयेय लागयेवहि लागयेमहि। ततः आशीलिङि परस्मैपदपक्षे लाग्यात् लाग्यास्तां लाग्यासुः लाग्याः लाग्यास्तं लाग्यास्त लाग्यासं लाग्यास्व लाग्यास्म। आत्मनेपदपक्षे लागयीषीष्ट लागयीषीयास्तां लागयीषीरन् लागयीषीष्ठाः लागयीषीयास्थां लागयीषीढ्वं लागयीषीय लागयीषीवहि लागयीषीमहि। लुङि परस्मैपदपक्षे अलीलगत् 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 अलीलगताम् अलीलगन् अलीलगः अलीलगतम् अलीलगत अलीलगम् अलीलगाव अलीलगाम। आत्मनेपदपक्षे अलीलगत अलीलगेताम् अलीलगन्त अलीलगथाः अलीलगेथाम् अलीलगध्वम् अलीलगे अलीलगावहि अलीलगामहि। लृङि परस्मैपदपक्षे अलागयिष्यत् अलागयिष्यताम् अलागयिष्यन् अलागयिष्यः अलागयिष्यतम् अलागयिष्यत अलागयिष्यम् अलागयिष्याव अलागयिष्याम। आत्मनेपदपक्षे
अलागयिष्यत अलागयिष्येताम् अलागयिष्यन्त अलागयिष्यथाः अलागयिष्येथाम् अलागयिष्यध्वम् अलागयिष्ये अलागयिष्यावहि अलागयिष्यामहि इति एते धातवः अत्र भवन्ति। अग्रे धातुः अग्रे कथयति ग्रन्थकारः रघ इत्येके रघ इत्यन्ये नाम अत्र आस्वादनार्थे केचन रघ इति धातुं पठन्ति, केचन रघ इति च पठन्ति। अस्तु, रघ इत्येतस्य णिचि राघि इति धातुः भवति, अतः तस्य लटि परस्मैपदपक्षे राघयति राघयतः राघयन्ति राघयसि राघयथः राघयथ राघयामि राघयावः राघयामः। आत्मनेपदपक्षे राघयते राघयेते राघयन्ते राघयसे राघयेथे राघयध्वे राघये राघयावहे राघयामहे इति इमानि रूपाणि भवन्ति। ततः लिटि परस्मैपदपक्षे राघयाञ्चकार राघयाञ्चक्रतुः राघयाञ्चक्रुः राघयाञ्चकर्थ राघयाञ्चक्रतुः राघयाञ्चक्र राघयाञ्चकार राघयाञ्चकर राघयाञ्चकृव राघयाञ्चकृम। भुवि लिटि राघयां बभूव राघयां बभूवतुः राघयां बभूवुः राघयां बभूविथ राघयां बभूवथुः राघयां बभूव राघयां बभूव राघयां बभूविव राघयां बभूविम। ततः लिटि असि असि लिटि राघयामास राघयामासतुः राघयामासुः राघयामासिथ राघयामासथुः राघयामास राघयामास राघयामासिव राघयामासिम। लुटि परस्मैपदपक्षे राघयिता नैव लिटि आत्मनेपदपक्षे राघयाञ्चक्रे राघयाञ्चक्राते राघयाञ्चक्रिरे राघयाञ्चक्रुषे राघयाञ्चक्राथे राघयाञ्चक्रुड्ढे राघयाञ्चक्रे राघयाञ्चक्रुवहे राघयाञ्चक्रुमहे। लुटि परस्मैपदपक्षे राघयिता राघयितारौ राघयितारः राघयितासि राघयितास्थः राघयितास्थ राघयितास्मि राघयितास्वः राघयितास्मः। आत्मनेपदपक्षे राघयिता राघयितारौ राघयितारः राघयितासे राघयितासाथे राघयिताध्वे राघयिताहे राघयितास्वहे राघयितास्महे। ततः लृटि परस्मैपदपक्षे राघयिष्यति राघयिष्यतः राघयिष्यन्ति राघयिष्यसि राघयिष्यथः राघयिष्यथ राघयिष्यामि राघयिष्यावः राघयिष्यामः। आत्मनेपदपक्षे राघयिष्यते राघयिष्येते राघयिष्यन्ते राघयिष्यसे राघयिष्येथे राघयिष्यध्वे राघयिष्ये राघयिष्यावहे राघयिष्यामहे। लोटि परस्मैपदपक्षे राघयतु राघयतात् राघयतां राघयन्तु राघय राघयतात् राघयतं राघयत राघयाणि राघयाव राघयाम। आत्मनेपदपक्षे राघयतां राघयेतां राघयन्तां राघयस्व राघयेथां राघयध्वं राघयै राघयावहै राघयामहै। ततः लङि परस्मैपदपक्षे अराघयत् अराघयताम् अराघयन् अराघयः अराघयतम् अराघयत अराघयम् अराघयाव अराघयाम। आत्मनेपदपक्षे अराघयत अराघयेताम् अराघयन्त अराघयथाः अराघयेथाम् अराघयध्वम् अराघये अराघयावहि अराघयामहि। विधिलिङि परस्मैपदपक्षे राघयेत् राघयेतां राघयेयुः राघयेः राघयेतं राघयेत राघयेयं राघयेव राघयेम। आत्मनेपदपक्षे राघयेत राघयेयातां राघयेरन् राघयेथाः राघयेयाथां राघयेध्वं राघयेय राघयेवहि राघयेमहि। आशीर्लिङि परस्मैपदपक्षे राघ्यात् राघ्यास्तां राघ्यासुः राघ्याः राघ्यास्तं राघ्यास्त राघ्यासं राघ्यास्व राघ्यास्म। आत्मनेपदपक्षे राघयीषीष्ठ राघयीषीयास्तां राघयीषीरन् राघयीषीष्ठाः राघयीषीयास्थां राघयीषीढ्वं राघयीषीय राघयीषीवहि राघयीषीमहि। लुङि परस्मैपदपक्षे अरीरघत् अरीरघे अरीरघत् अरीरघताम् अरीरघन् अरीरघः अरीरघत् अरीरघतम् अरीरघत अरीरघम् अरीरघाव अरीरघम। आत्मनेपदपक्षे
लुङि आत्मनेपदपक्षे अरीरघता अरीरघेताम् अरीरघन्त अरीरघथाः अरीरघेथाम् अरीरघध्वम् अरीरघे अरीरघावहि अरीरघामहि। लृङि परस्मैपदपक्षे अराघयिष्यत् अराघयिष्यताम् अराघयिष्यन् अराघयिष्यः अराघयिष्यतम् अराघयिष्यत अराघयिष्यम् अराघयिष्याव अराघयिष्याम। आत्मनेपदपक्षे अराघयिष्यत अराघयिष्येताम् अराघयिष्यन्त अराघयिष्यथाः अराघयिष्येथाम् अराघयिष्यध्वम् अराघयिष्ये अराघयिष्यावहि अराघयिष्यामहि इति रूपाणि भवन्ति। रग इत्यन्ये इति कथयति। तथा चेत् ण्यन्तः रागी इति धातुः भवति, तस्य लटि परस्मैपदपक्षे रागयति रागयतः रागयन्ति रागयसि रागयथः रागयथा रागयामि रागयावः रागयामः। आत्मनेपदपक्षे रागयते रागयेते रागयन्ते रागयसे रागयेथे रागयध्वे रागये रागयावहे रागयामहे। ततः लिटि परस्मैपदपक्षे रागयान् चकार रागयान् चक्रतुः रागयान् चक्रुः रागयान् चकर्थ रागयान् चक्रतुः रागयान् चक्र रागयान् चकार रागयान् चकर रागयान् चक्रुव रागयान् चक्रुम। भुविलिटि रागयां बभूव रागयां बभूवतुः रागयां बभूवुः रागयां बभूविथ रागयां बभूवथुः रागयां बभूव रागयां बभूव रागयां बभूविव रागयां बभूविम। असिलिटि रागयामास रागयामासतुः रागयामासुः रागयामासिथ रागयामासथुः रागयामास रागयामास रागयामासिव रागयामासिम। लुटि परस्मैपदपक्षे रागयिता रागयितारौ रागयितारः रागयितासि रागयितास्थः रागयितास्थ रागयितास्मि रागयितास्वः रागयितास्मः। आत्मनेपदपक्षे रागयिता रागयितारौ रागयितारः रागयितासे रागयितासाथे रागयिताध्वे रागयिताहे रागयितास्वहे रागयितास्महे। ततः लृटि परस्मैपदपक्षे रागयिष्यति रागयिष्यतः रागयिष्यन्ति रागयिष्यसि रागयिष्यथः रागयिष्यथ रागयिष्यामि रागयिष्यावः रागयिष्यामः। आत्मनेपदपक्षे रागयिष्यते रागयिष्येते रागयिष्यन्ते रागयिष्यसे रागयिष्येथे रागयिष्यध्वे रागयिष्ये रागयिष्यावहे रागयिष्यामहे। लोटि परस्मैपदपक्षे रागयतु रागयताम् रागयतु रागयतात् रागयतां रागयन्तु रागय रागयतात् रागयतं रागयत रागयाणि रागयाव रागयाम। आत्मनेपदपक्षे रागयतां रागयेतां रागयन्तां रागयस्व रागयेथां रागयध्वं रागयै रागयावहै रागयामहि। लङि परस्मैपदपक्षे अरागयत् अरागयताम् अरागयन् अरागयः अरागयतम् अरागयत अरागयम् अरागयाव अरागयाम। आत्मनेपदपक्षे अरागयत अरागयेताम् अरागयन्त अरागयथाः अरागयेथाम् अरागयध्वम् अरागये अरागयावहि अरागयामहि। विधिलिङि परस्मैपदपक्षे रागयेत रागयेतां रागयेयुः रागयेः रागयेतं रागयेत रागयेयं रागयेव रागयेम। आत्मनेपदपक्षे रागयेत रागयेयातां रागयेरन् रागयेथाः रागयेयाथां रागयेध्वं रागयेय रागयेवहि रागयेमहि। आशीर्लिङि परस्मैपदपक्षे राज्ञात् राज्ञास्तां राज्ञासुः राज्ञाः राज्ञास्तं राज्ञास्त राज्ञासं राज्ञास्व राज्ञास्म। आत्मनेपदपक्षे रागयीषीष्ट रागयीषीयास्तां रागयीषीरन् रागयीषीष्ठाः रागयीषीयास्थां रागयीषीढ्वं रागयीषीय रागयीषीवहि रागयीषीमहि। लुङि परस्मैपदपक्षे अरीरगत् अरीरगताम् अरीरगन् अरीरगः अरीरगतम् अरीरगत अरीरगम् अरीरगाव अरीरगाम। आत्मनेपदपक्षे अरीरगत अरीरगेताम् अरीरगन्त
अरीरगथाः अरीरगेथाम् अरीरगध्वम् अरीरगे अरीरगावहि अरीरगामहि लृङि परस्मैपदपक्षय अरागयिष्यत् अरागयिष्यताम् अरागयिष्यन् अरागयिष्यः अरागयिष्यतम् अरागयिष्यत अरागयिष्यम् अरागयिष्याव अरागयिष्याम आत्मनेपदपक्षे अरागयिष्यत अरागयिष्येताम् अरागयिष्यन्त अरागयिष्यथाः अरागयिष्येथाम् अरागयिष्यध्वम् अरागयिष्ये अरागयिष्यावहि अरागयिष्यामहि इति मतभेदपूर्वकम् अपि रूपाणि अस्माभिः उक्तानि रघरगधातोः। अग्रे अस्ति अञ्चुविशेषणे इति व्यावर्तने इत्यर्थः। विशेषणं नाम व्यावर्तनं। तत्र अग्रे कथ्यते ऊदित्वम् इडविकल्पार्थम् इति उदितो वा इति अण्यन्तात् क्त्वायाम् इडविकल्पार्थम् इत्यर्थः। अण्यन्तात् तु णिचा व्यवधानात् इडविकल्पस्य न प्रसक्तिरिति भावः इति कथयति। अतः एव मूले उक्तं खलु उदित्वम् इडविकल्पार्थम्। अग्रे कथयति नन्वस्य नित्यण्यन्तत्वात् अण्यन्तत्वम् असिद्धम् इत्यत आह अत एवेति नाम अत एव विभाषितो णिच् अञ्चति नाम उदित्करणसामर्थ्यादेव अत्र णिच् विकल्पः णिच् विकल्प्यते इति भावः। अस्तु, तत्र अग्रे किं कथयति एवं श्रुधुजसु प्रभृतीनामपि बोध्यं नाम पूर्वं पठिताः ये श्रुधुजसु इत्यादयः तेषामपि इत्थमेव बोध्यमिति भावः। अस्तु, तर्हि णिचि अञ्चि धातुः सिद्धः भवति। तस्य लटिपरस्मैपदपक्षे अञ्चयति अञ्चयतः अञ्चयन्ति अञ्चयसि अञ्चयथः अञ्चयथ अञ्चयामि अञ्चयावः अञ्चयामः आत्मनेपदपक्षे अञ्चयते अञ्चयेते अञ्चयन्ते अञ्चयसे अञ्चयेथे अञ्चयध्वे अञ्चये अञ्चयावहे अञ्चयामहे। लिटिपरस्मैपदपक्षे अञ्चयाञ्चकार अञ्चयाञ्चक्रतुः अञ्चयाञ्चक्रुः अञ्चयाञ्चकर्थ अञ्चयाञ्चकृथुः अञ्चयाञ्चक्र अञ्चयाञ्चकार अञ्चयाञ्चकर अञ्चयाञ्चकृव अञ्चयाञ्चकृम। भुवि लिटि अञ्चयां बभूव अञ्चयां बभूवतुः अञ्चयां बभूवुः अञ्चयां बभूविथ अञ्चयां बभूवथुः अञ्चयां बभूव अञ्चयां बभूव अञ्चयां बभूविव अञ्चयां बभूविम। ततः असिलिटि अञ्चयामास अञ्चयामासतुः अञ्चयामासुः अञ्चयामासिथ अञ्चयामासथुः अञ्चयामास अञ्चयामास अञ्चयामासिव अञ्चयामासिम। आत्मनेपदपक्षे अञ्चयाञ्चक्रे अञ्चयाञ्चक्राते अञ्चयाञ्चक्रिरे अञ्चयाञ्चकृषे अञ्चयाञ्चक्राथे अञ्चयाञ्चकृड्ढे अञ्चयाञ्चक्रे अञ्चयाञ्चक्रुवहे अञ्चयाञ्चकृमहे। लुटिपरस्मैपदपक्षे अञ्चयान् अञ्चयिता अञ्चयितारौ अञ्चयितारः अञ्चयितासि अञ्चयितास्थः अञ्चयितास्थ अञ्चयितास्मि अञ्चयितास्वः अञ्चयितास्मः। आत्मनेपदपक्षे अञ्चयिता अञ्चयितारौ अञ्चयितारः अञ्चयितासे अञ्चयितासाथे अञ्चयिताध्वे अञ्चयिताहे अञ्चयितास्वहे अञ्चयितास्महे। लृटिपरस्मैपदपक्षे अञ्चयिष्यति अञ्चयिष्यतः अञ्चयिष्यन्ति अञ्चयिष्यसि अञ्चयिष्यथः अञ्चयिष्यथ अञ्चयिष्यामि अञ्चयिष्यावः अञ्चयिष्यामः। आत्मनेपदपक्षे अञ्चयिष्यते अञ्चयिष्येते अञ्चयिष्यन्ते अञ्चयिष्यसे अञ्चयिष्येथे अञ्चयिष्यध्वे अञ्चयिष्ये अञ्चयिष्यावहे अञ्चयिष्यामहे। लोटिपरस्मैपदपक्षे अञ्चयतु अञ्चयतात् अञ्चयताम् अञ्चयन्तु अञ्चय अञ्चयतात् अञ्चयतम् अञ्चयत अञ्चयानि अञ्चयाव अञ्चयाम। आत्मनेपदपक्षे अञ्चयताम् अञ्चयेताम् अञ्चयन्ताम् अञ्चयस्व अञ्चयेथाम् अञ्चयध्वम् अञ्चयै अञ्चयावहै अञ्चयामहै। ततः अग्रे लङ्लकारे आडजादीनाम् आडश्चति स्मर्तव्यं। परस्मैपदपक्षे आञ्चयत् आञ्चयताम् आञ्चयन् आञ्चयः आञ्चयतम् आञ्चयत आञ्चयम् आञ्चयाव आञ्चयाम। आत्मनेपदपक्षे आञ्चयत आञ्चयेताम् आञ्चयन्त आञ्चयथाः आञ्चयेथाम् आञ्चयध्वम्
आञ्चये आञ्चयावहि आञ्चयामहि। विधिलिङ्गे परस्मैपदपक्षे अञ्चयेत् अञ्चयेताम् अञ्चयेयुः अञ्चयेः अञ्चयेतम् अञ्चयेत अञ्चयेयम् अञ्चयेव अञ्चयेम। आत्मनेपदपक्षे अञ्चयेत अञ्चयेयाताम् अञ्चयेरन् अञ्चयेथाः अञ्चयेयाथाम् अञ्चयेध्वम् अञ्चयेय अञ्चयेवहि अञ्चयेमहि। आशीलिङ्गे परस्मैपदपक्षे अञ्च्यात् अञ्च्यास्ताम् अञ्च्यासुः अञ्च्याः अञ्च्यास्तम् अञ्च्यास्ता अञ्च्यासम् अञ्च्यास्व अञ्च्यास्म। आत्मनेपदपक्षे अञ्चयीषीष्ठ अञ्चयीषीयास्ताम् अञ्चयीषीरन् अञ्चयीषीष्ठाः अञ्चयीषीयास्थाम् अञ्चयीषीढ्वम् अञ्चयीषीय अञ्चयीषीवहि अञ्चयीषीमहि। नुङि परस्मैपदपक्षे आञ्चिचत् आञ्चिचत्ताम् आञ्चिचन् आञ्चिचः आञ्चिचतम् आञ्चिचता आञ्चिचम् आञ्चिचाव आञ्चिचाम। आत्मनेपदपक्षे आञ्चिचता आञ्चिचेताम् आञ्चिचन्त आञ्चिचथाः आञ्चिचेथाम् आञ्चिचध्वम् आञ्चिचे आञ्चिचावहि आञ्चिचामहि। लृङि परस्मैपदपक्षे आञ्चयिष्यत् आञ्चयिष्यताम् आञ्चयिष्यन् आञ्चयिष्यः आञ्चयिष्यतम् आञ्चयिष्यत आञ्चयिष्यम् आञ्चयिष्याव आञ्चयिष्याम। आत्मनेपदपक्षे आञ्चयिष्यत आञ्चयिष्येताम् आञ्चयिष्यन्त आञ्चयिष्यथाः आञ्चयिष्येथाम् आञ्चयिष्यध्वम् आञ्चयिष्ये आञ्चयिष्यावहि आञ्चयिष्यामहि। ततः णिजभावपक्षे अपि रूपाणि भवन्ति। अतः तत्र मूले अञ्चति इति रूपं दृश्यते। लटि अञ्चति अञ्चतः अञ्चन्ति अञ्चसि अञ्चथः अञ्चथ अञ्चामि अञ्चावः अञ्चामः। लिटि नुडागमः तस्मान्नुडुद्विहलः इत्यादिकं स्मर्तव्यम्। आनञ्च आनञ्चतुः आनञ्चुः आनञ्चिथः आनञ्चथुः आनञ्च आनञ्च आनञ्चिव आनञ्चिम। लुटि लिटि उक्तानि अधुना लुटि अञ्चिता अञ्चितारौ अञ्चितारः अञ्चितासि अञ्चितास्थः अञ्चितास्थ अञ्चितास्मि अञ्चितास्वः अञ्चितास्मः। लृटि अञ्चिष्यति अञ्चिष्यतः अञ्चिष्यन्ति अञ्चिष्यसि अञ्चिष्यत्थः अञ्चिष्यथ अञ्चिष्यामि अञ्चिष्यावः अञ्चिष्यामः। लोटि अञ्चतु अञ्चतात् अञ्चताम् अञ्चन्तु अञ्च अञ्चतात् अञ्चतम् अञ्चत अञ्चानि अञ्चाव अञ्चाम। लङि नैव लुङ् एवं लङि आञ्चत् आञ्चताम् आञ्चन् आञ्चः आञ्चतम् आञ्चत आञ्चम् आञ्चाव आञ्चाम। विधिङि अञ्चेत् अञ्चेताम् अञ्चेयुः अञ्चेः अञ्चेतम् अञ्चेत अञ्चेयम् अञ्चेव अञ्चेम। आशिलिङि अञ्च्यात् अञ्च्यास्ताम् अञ्च्यासुः अञ्च्याः अञ्च्यास्तम् अञ्च्यास्ता अञ्च्यासम् अञ्च्यास्व अञ्च्यास्म। लुङि आञ्चीत् आञ्चिष्टाम् आञ्चिषुः आञ्चीः आञ्चिष्टम् आञ्चिष्टा आञ्चिषम् आञ्चिष्व आञ्चिष्म। लृङि आञ्चिष्यत् आञ्चिष्यताम् आञ्चिष्यन् आञ्चिष्यः आञ्चिष्यतम् आञ्चिष्यत आञ्चिष्यम् आञ्चिष्याव आञ्चिष्याम इति इमानि अत्र रूपाणि भवन्ति। तदनन्तरम् अग्रिमः धातुः द्रष्टव्यः लिगि चित्रीकरणे। अस्यापि इदित्करणसामर्थ्यात् णिजः पाक्षिकत्वं भवति। अतः लिङ्गयति लिङ्गति इति रूपद्वयम् अत्र भवति। तत्र णिचि सति नुमि च सति इदित्वान्नुमि सति लिङ्गि इति धातुः भवति। अतः लटि परस्मैपदपक्षे लिङ्गयति लिङ्गयतः लिङ्गयन्ति लिङ्गयसि लिङ्गयथः लिङ्गयथ लिङ्गयामि लिङ्गयावः लिङ्गयामः। आत्मनेपदपक्षे लिङ्गयते लिङ्गयेते लिङ्गयन्ते लिङ्गयसे लिङ्गयेथे लिङ्गयध्वे लिङ्गये लिङ्गयावहे लिङ्गयामहे। लिटि परस्मैपदपक्षे लिङ्गयाञ्चकार लिङ्गयाञ्चक्रतुः लिङ्गयाञ्चक्रुः लिङ्गयाञ्चकर्थ लिङ्गयाञ्चकृतुः लिङ्गयाञ्चक्र लिङ्गयाञ्चकार लिङ्गयाञ्चक्र लिङ्गयाञ्चकृव लिङ्गयाञ्चकृम। लिटि भुवि भुवि लिटि क्षन्तव्यः कथञ्चिदपि वक्तुं शक्यते। अस्तु वस्तुतः भूधातोः लिडन्तः नाम भूधातोः अनुप्रयोगे लिटि इति भावः भवति मम। अस्तु लिङ्गयां बभूव लिङ्गयां बभूवतुः लिङ्गयां बभूवुः लिङ्गयां बभूविथ लिङ्गयां बभूवथुः लिङ्गयां बभूव लिङ्गयां बभूव लिङ्गयां बभूविव लिङ्गयां बभूविम। असिलिटि लिङ्गयामास लिङ्गयामासतुः लिङ्गयामासुः लिङ्गयामासिथ लिङ्गयामासतुः लिङ्गयामास लिङ्गयामास लिङ्गयामासिव लिङ्गयामासिम।
लुटि नैव आत्मनेपदपक्षे लिटि लिङ्गयामा लिङ्गयाञ्चक्रे लिङ्गयाञ्चक्राते लिङ्गयाञ्चक्रिरे लिङ्गयाञ्चकृषे लिङ्गयाञ्चक्राथे लिङ्गयाञ्चकृड्भे लिङ्गयाञ्चक्रे लिङ्गयाञ्चकृभे लिङ्गयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे लिङ्गयिता लिङ्गयितारौ लिङ्गयितारः लिङ्गयितासि लिङ्गयितास्थः लिङ्गयितास्था लिङ्गयितास्मि लिङ्गयितास्वः लिङ्गयितास्मः। आत्मनेपदपक्षे लिङ्गयिता लिङ्गयितारौ लिङ्गयितारः लिङ्गयितासे लिङ्गयितासाथे लिङ्गयिताद्भे लिङ्गयिताहे लिङ्गयितास्वहे लिङ्गयितास्महे। लृटि परस्मैपदपक्षे लिङ्गयिष्यति लिङ्गयिष्यतः लिङ्गयिष्यन्ति लिङ्गयिष्यसि लिङ्गयिष्यथः लिङ्गयिष्यथ लिङ्गयिष्यामि लिङ्गयिष्यावः लिङ्गयिष्यामः। आत्मनेपदपक्षे लिङ्गयिष्यते लिङ्गयिष्येते लिङ्गयिष्यन्ते लिङ्गयिष्यसे लिङ्गयिष्येथे लिङ्गयिष्यध्वे लिङ्गयिष्ये लिङ्गयिष्यावहे लिङ्गयिष्यामहे। लोटि परस्मैपदपक्षे लिङ्गयतु लिङ्गयतात् लिङ्गयतां लिङ्गयन्तु लिङ्गय लिङ्गयतात् लिङ्गयतं लिङ्गयत लिङ्गयानि लिङ्गयाव लिङ्गयाम। आत्मनेपदपक्षे लिङ्गयतां लिङ्गयेतां लिङ्गयन्तां लिङ्गयस्व लिङ्गयेथां लिङ्गयध्वं लिङ्गयै लिङ्गयावहै लिङ्गयामहै। लङि परस्मैपदपक्षे अलिङ्गयत् अलिङ्गयताम् अलिङ्गयन् अलिङ्गयः अलिङ्गयतम् अलिङ्गयत अलिङ्गयम् अलिङ्गयाव अलिङ्गयाम। आत्मनेपदपक्षे अलिङ्गयत अलिङ्गयेताम् अलिङ्गयन्त अलिङ्गयथाः अलिङ्गयेथाम् अलिङ्गयध्वम् अलिङ्गये अलिङ्गयावहि अलिङ्गयामहि। ततः विधिलिङ्गि परस्मैपदपक्षे लिङ्गयेत् लिङ्गयेतां लिङ्गयेयुः लिङ्गयेः लिङ्गयेतं लिङ्गयेत लिङ्गयेयं लिङ्गयेव लिङ्गयेम। आत्मनेपदपक्षे लिङ्गयेत लिङ्गयेयातां लिङ्गयेरन् लिङ्गयेथाः लिङ्गयेयाथां लिङ्गयेध्वं लिङ्गयेय लिङ्गयेवहि लिङ्गयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे लिङ्ग्यात् लिङ्ग्यास्तां लिङ्ग्यासुः लिङ्ग्याः लिङ्ग्यास्तं लिङ्ग्यास्ता लिङ्ग्यासं लिङ्ग्यास्व लिङ्ग्यास्म। आत्मनेपदपक्षे लिङ्गयतां लिङ्गयेतां लिङ्गयन्तां लिङ्गयस्व लिङ्गयेथां लिङ्गयध्वं लिङ्गयै लिङ्गयावहै लिङ्गयामहै। लुङि परस्मैपदपक्षे अलिङ्गयत् अलिङ्गयताम् अलिङ्गयन् अलिङ्गयः अलिङ्गयतम् अलिङ्गयत अलिङ्गयम् अलिङ्गयाव अलिङ्गयाम। आत्मनेपदपक्षे अलिङ्गयत अलिङ्गयेताम् अलिङ्गयन्त अलिङ्गयथाः अलिङ्गयेथाम् अलिङ्गयध्वम् अलिङ्गये अलिङ्गयावहि अलिङ्गयामहि। विधिलिङ्गि परस्मैपदपक्षे लिङ्गयेत् लिङ्गयेतां लिङ्गयेयुः लिङ्गयेः लिङ्गयेतं लिङ्गयेत लिङ्गयेयं लिङ्गयेव लिङ्गयेम। आत्मनेपदपक्षे लिङ्गयेत लिङ्गयेयातां लिङ्गयेरन् लिङ्गयेथाः लिङ्गयेयाथां लिङ्गयेध्वं लिङ्गयेय लिङ्गयेवहि लिङ्गयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे लिङ्ग्यात् लिङ्ग्यास्तां लिङ्ग्यासुः लिङ्ग्याः लिङ्ग्यास्तं लिङ्ग्यास्त लिङ्ग्यासं लिङ्ग्यास्व लिङ्ग्यास्म। आत्मनेपदपक्षे लिङ्गयीषीष्टलिङ्गयीषीयास्तां लिङ्गयीषीरन् लिङ्गयीषीष्ठाः लिङ्गयीषीयास्थां लिङ्गयीषीध्वं लिङ्गयीषीय लिङ्गयीषीवहि लिङ्गयीषीमहि। लुङि परस्मैपदपक्षे अलिलिङ्गत् अलिलिङ्गताम् अलिलिङ्गन् अलिलिङ्गः अलिलिङ्गतम् अलिलिङ्गत अलिलिङ्गम् अलिलिङ्गाव अलिलिङ्गाम। आत्मनेपदपक्षे अलिलिङ्गत अलिलिङ्गेताम् अलिलिङ्गन्त अलिलिङ्गथाः अलिलिङ्गेथाम् अलिलिङ्गध्वम् अलिलिङ्गे अलिलिङ्गावहि अलिलिङ्गामहि। लृङि परस्मैपदपक्षे अलिङ्गयिष्यत् अलिङ्गयिष्यताम् अलिङ्गयिष्यन् अलिङ्गयिष्यः अलिङ्गयिष्यतम् अलिङ्गयिष्यत अलिङ्गयिष्यम् अलिङ्गयिष्याव अलिङ्गयिष्याम। आत्मनेपदपक्षे अलिङ्गयिष्यत अलिङ्गयिष्येताम् अलिङ्गयिष्यन्त अलिङ्गयिष्यथाः अलिङ्गयिष्येथाम् अलिङ्गयिष्यध्वम् अलिङ्गयिष्ये अलिङ्गयिष्यावहि अलिङ्गयिष्यामहि। निजभावपक्षे लटि लिङ्गति लिङ्गतः लिङ्गन्ति लिङ्गसि लिङ्गथः लिङ्गथ लिङ्गामि लिङ्गावः लिङ्गामः। लिटि लिलिङ्ग लिलिङ्गतुः लिलिङ्गुः लिलिङ्गिथ लिलिङ्गथुः लिलिङ्ग लिलिङ्ग लिलिङ्गिव लिलिङ्गिम। लुटि लिङ्गिता लिङ्गितारो लिङ्गितारः लिङ्गितासि लिङ्गितास्थः लिङ्गितास्थ लिङ्गितास्मि लिङ्गितास्वः लिङ्गितास्मः। लृटि लिङ्गिष्यति लिङ्गिष्यतः लिङ्गिष्यन्ति लिङ्गिष्यसि लिङ्गिष्यथः लिङ्गिष्यथ लिङ्गिष्यामि लिङ्गिष्यावः लिङ्गिष्यामः। लोटि
लिङ्गतु लिङ्गतात् लिङ्गतां लिङ्गन्तु लिङ्गलिङ्गतात् लिङ्गतं लिङ्गत लिङ्गानि लिङ्गाव लिङ्गाम लङि अलिङ्गत् अलिङ्गताम् अलिङ्गन् अलिङ्गः अलिङ्गतम् अलिङ्गत अलिङ्गम् अलिङ्गाव अलिङ्गाम विधिलिङि लिङ्गेत लिङ्गेतां लिङ्गेयुः लिङ्गेः लिङ्गेतं लिङ्गेत लिङ्गेयं लिङ्गेव लिङ्गेम आशीर्लिङि लिङ्ग्यात् लिङ्ग्यास्तां लिङ्ग्यासुः लिङ्ग्याः लिङ्ग्यास्तं लिङ्ग्यास्त लिङ्ग्यासं लिङ्ग्यास्व लिङ्ग्यास्म लुङि अलिङ्गीत् अलिङ्गिष्टाम् अलिङ्गिषुः अलिङ्गीः अलिङ्गिष्टम् अलिङ्गिष्ट अलिङ्गिषम् अलिङ्गिष्व अलिङ्गिष्म आशीर्लिङि अलिङ्गिष्यत् अलिङ्गिष्यताम् अलिङ्गिष्यन् अलिङ्गिष्यः अलिङ्गिष्यतम् अलिङ्गिष्यत अलिङ्गिष्यम् अलिङ्गिष्याव अलिङ्गिष्याम इति इमानि रूपाणि भवन्ति। अग्रे धातुः भवति मोदसंसर्गे मोदयति इति मूले कथयति सक्तून् घृतेन नाम प्रयोगं कथयति मोदयति सक्तून् घृतेन नाम संसर्गः नाम मिश्रणविशेषः नाम सक्तून् घृतेन मोदयति नाम संसर्गयति अथवा मिश्रयति इति वा तत्र अवगन्तव्यं नाम वाक्येन अर्थः स्फुटः कृतः ग्रन्थकारेण तदेव णिचि लघुपदगुणे च सति मोदि इति धातुः भवति। अतः लिटि परस्मैपदपक्षे मोदयति मोदयतः मोदयन्ति मोदयसि मोदयथः मोदयथ मोदयामि मोदयावः मोदयामः आत्मनेपदपक्षे मोदयते मोदयेते मोदयन्ते मोदयसे मोदयेथे मोदयध्वे मोदये मोदयावहे मोदयामहे लिटि परस्मैपदपक्षे मोदयाञ्चकार मोदयाञ्चक्रतुः मोदयाञ्चक्रुः मोदयाञ्चकर्थ मोदयाञ्चक्रतुः मोदयाञ्चक्र मोदयाञ्चकार मोदयाञ्चक्र मोदयाञ्चकृव मोदयाञ्चकृम भुवि लिटि मोदयां बभूव मोदयां बभूवतुः मोदयां बभूवुः मोदयां बभूविथ मोदयां बभूवथुः मोदयां बभूव मोदयां बभूव मोदयां बभूविव मोदयां बभूविम असिलिटि मोदयामास मोदयामासतुः मोदयामासुः मोदयामासिथ मोदयामासथुः मोदयामास मोदयामास मोदयामासिव मोदयामासिम आत्मनेपदपक्षे मोदयाञ्चक्रे मोदयाञ्चक्राते मोदयाञ्चक्रिरे मोदयाञ्चकृषे मोदयाञ्चक्राथे मोदयाञ्चकृड्वे मोदयाञ्चक्रे मोदयाञ्चकृवहे मोदयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे मोदयिता मोदयितारः क्षन्तव्यः मोदयिता मोदयितारौ मोदयितारः मोदयितासि मोदयितास्थः मोदयितास्थ मोदयितास्मि मोदयितास्वः मोदयितास्मः आत्मनेपदपक्षे मोदयिता मोदयितारौ मोदयितारः मोदयितासे मोदयितासाथे मोदयिताध्वे मोदयिताहे मोदयितास्वहे मोदयितास्महे लृटि परस्मैपदपक्षे मोदयिष्यति मोदयिष्यतः मोदयिष्यन्ति मोदयिष्यसि मोदयिष्यथः मोदयिष्यथ मोदयिष्यामि मोदयिष्यावः मोदयिष्यामः आत्मनेपदपक्षे मोदयिष्यते मोदयिष्येते मोदयिष्यन्ते मोदयिष्यसे मोदयिष्येथे मोदयिष्यध्वे मोदयिष्ये मोदयिष्यावहे मोदयिष्यामहे लोटि परस्मैपदपक्षे मोदयतु मोदयतात् मोदयतां मोदयन्तु मोदय मोदयतात् मोदयतं मोदयत मोदयानि मोदयाव मोदयाम आत्मनेपदपक्षे मोदयतां मोदयेतां मोदयन्तां मोदयस्व मोदयेथां मोदयध्वं मोदयै मोदयावहै मोदयामहै लङि परस्मैपदपक्षे अमोदयत् अमोदयताम् अमोदयन् अमोदयः अमोदयतम् अमोदयत अमोदयम् अमोदयाव अमोदयाम ततः आत्मनेपदपक्षे अमोदयता अमोदयेताम् अमोदयन्त अमोदयथाः अमोदयेथाम् अमोदयध्वम् अमोदये अमोदयावहि अमोदयामहि विधिलिङि परस्मैपदपक्षे मोदयेत् मोदयेतां मोदयेयुः मोदयेः मोदयेतं मोदयेत मोदयेयं मोदयेव मोदयेम आत्मनेपदपक्षे मोदयेत मोदयेयातां मोदयेरन् मोदयेथाः मोदयेयाथां मोदयेध्वं मोदयेय मोदयेवहि मोदयेमहि आशीर्लिङि परस्मैपदपक्षे मोद्यात् मोद्यास्तां मोद्यासुः मोद्याः मोद्यास्तं मोद्यास्त मोद्यासं मोद्यास्व मोद्यास्म आत्मनेपदपक्षे मोदयी शीष्ठ मोदयी शीयास्तां मोदयी शीरन्
मोदयीषीष्ठाः मोदयीषीयास्थां मोदयीषीढ्वं मोदयीषीय मोदयीषीवहि मोदयीषीमहि। ततः लुङि परस्मैपदपक्षे अमुमुदत् अमुमुदताम् अमुमुदन् अमुमुदः अमुमुदतम् अमुमुदत अमुमुदम् अमुमुदाव अमुमुदाम। आत्मनेपदपक्षे अमुमुदता अमुमुदेताम् अमुमुदन्त अमुमुदथाः अमुमुदेथाम् अमुमुदध्वम् अमुमुदे अमुमुदावहि अमुमुदामहि। लृङि परस्मैपदपक्षे अमोदयिष्यत् अमोदयिष्यताम् अमोदयिष्यन् अमोदयिष्यः अमोदयिष्यतम् अमोदयिष्यत अमोदयिष्यम् अमोदयिष्याव अमोदयिष्याम। आत्मनेपदपक्षे अमोदयिष्यत अमोदयिष्येताम् अमोदयिष्यन्त अमोदयिष्यथाः अमोदयिष्येथाम् अमोदयिष्यध्वम् अमोदयिष्ये अमोदयिष्यावहि अमोदयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे धातुः दृश्यते त्रासाधारणे ग्रहणे इत्येके वारणे इत्यन्ये इति एतावत्सु अर्थेषु अयं धातुः दृश्यते मतभेदेन। णिचि उपधावृद्धौ त्रासि इति धातुः सम्पन्नः भवति। अस्य लटि परस्मैपदपक्षे त्रासयति त्रासयतः त्रासयन्ति त्रासयसि त्रासयथः त्रासयथः त्रासयामि त्रासयावः त्रासयामः। आत्मनेपदपक्षे त्रासयते त्रासयेते त्रासयन्ते त्रासयसे त्रासयेथे त्रासयध्वे त्रासये त्रासयावहे त्रासयामहे। लीटि परस्मैपदपक्षे त्रासयाञ्चकार त्रासयाञ्चक्रतुः त्रासयाञ्चक्रुः त्रासयाञ्चकर्थ त्रासयाञ्चक्रतुः त्रासयाञ्चक्र त्रासयाञ्चकार त्रासयाञ्चकर त्रासयाञ्चकृव त्रासयाञ्चकृम। भुवि लिटि त्रासयां बभूव त्रासयां बभूवतुः त्रासयां बभूवुः त्रासयां बभूविथ त्रासयां बभूवथुः त्रासयां बभूव त्रासयां बभूव त्रासयां बभूविव त्रासयां बभूविम। असि लिटि त्रासयामास त्रासयामासतुः त्रासयामासुः त्रासयामासिथ त्रासयामासथुः त्रासयामास त्रासयामास त्रासयामासिव त्रासयामासिम। ततः आत्मनेपदपक्षे त्रासयिता त्रासयितारौ नैव त्रासयाञ्चक्रे त्रासयाञ्चक्राते त्रासयाञ्चक्रिरे त्रासयाञ्चकृषे त्रासयाञ्चक्राथे त्रासयाञ्चकृड्वे त्रासयाञ्चक्रे त्रासयाञ्चकृवहे त्रासयाञ्चकृमहे। लुटि परस्मैपदपक्षे त्रासयाञ्चकार त्रासयान् नैव त्रासयिता त्रासयितारौ त्रासयितारः त्रासयितासि त्रासयितास्थः त्रासयितास्थ त्रासयितास्मि त्रासयितास्वः त्रासयितास्मः। आत्मनेपदपक्षे त्रासयिता त्रासयितारौ त्रासयितारः त्रासयितासे त्रासयितासाथे त्रासयिताध्वे त्रासयिताहे त्रासयितास्वहे त्रासयितास्महे। लृटि परस्मैपदपक्षे त्रासयिष्यति त्रासयिष्यतः त्रासयिष्यन्ति त्रासयिष्यसि त्रासयिष्यथः त्रासयिष्यथ त्रासयिष्यामि त्रासयिष्यावः त्रासयिष्यामः। आत्मनेपदपक्षे त्रासयिष्यते त्रासयिष्येते त्रासयिष्यन्ते त्रासयिष्यसे त्रासयिष्येथे त्रासयिष्यध्वे त्रासयिष्ये त्रासयिष्यावहे त्रासयिष्यामहे इति इमानि रूपाणि लृट् लकारे भवन्ति। अग्रे लोट् लकारः वर्तते, परन्तु लोट् लकारादारभ्य रूपाणि वयम् अग्रिमे पाठे वदिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं वदामः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र 42,700 धातवः अत्र सम्पन्नाः भवन्ति। प्रकृतधातुपाठे उपद्विसहस्रं धातवः भवन्ति। तत्र चुरादिगणसमाप्तिपूर्वकं दशगण्याः अपि समाप्तिः
भवत्येव भविष्यत्येव। धातवः अधिकाः सन्ति, सूत्राणि न्यूनानि सन्ति। इतः अग्रिमप्रकरणेषु अपि इत्थमेव भविष्यति। तथापि चरैवैति चरैवैति इति कृत्वा सर्वं वयं साधयिष्यामः कृतसङ्कल्पाः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अपि च अस्य चुरादिप्रकरणस्य षड्विंशः पाठः अपि सम्पन्नताम् अत्र गतः भवति।